इन्दुमयसालमीडे तस्योत्तरतस्तुषारगिरिगौरम् अत्यन्तशिशिरमारुतमनयोर्मध्यं च चन्द्रिकोद्गारम् शृङ्गारसालमीडे शृङ्गोल्लसितं तदुत्तरे भागे मध्यस्थले तयोरपि महितां शृङ्गारपूर्विकां परिखां तत्र मणिनौ स्थिताभिस्तपनीया विरचिताग्निहस्ताभिः शृङ्गारदेवताभिः सहितं परिखाधिपं भजे मदनं शृङ्गारवर्णवर्यस्योत्तरतः सकलविबुधसंसेव्यं चिन्तामणिगणरचितं चिन्तां दूरीकरोतु मे सदनं मणिसदनसालयोरधिमध्यं दशताळभूमिरुहदीर्घैः पर्णैः सुवर्णवर्णैर्युक्तां काण्डैश्च योजनोत्तुङ्गैः मृदुलैस्ताळीपञ्चकमानैर्मिलितां च केसरकदम्बैः सन्ततगलितमरन्द स्रोतोर्निर्यन्मिलिन्दसन्दोहां पाटीरपवनबालकधाटी निर्यत्परागपिञ्जरितां कलहंसीकुलकलकलकूलं कषनिनदनिचयकमनीयां पद्माटवीं भजामः परिमलकल्लोलपक्ष्मलोपान्तां वलयितमूर्तिर्भगवान् वह्निः क्रोशोन्नतश्चिरं पायात् तत्राधारे देव्याः पात्रीरूपः प्रभाकरः श्रीमान् द्वादशकलासमेतो ध्वान्तं मम बहुलमान्तरं भिन्द्यात् तस्मिन् दिने सपात्रे तरङ्गितामोदममृतमयमर्घ्यं चन्द्रकलात्मकममृतं सान्द्रीकुर्यादमन्दमानन्दम् अमृते तस्मिन्नभितो विहरन्त्यो विविधमणितरणिभाजः षोडशकलाः सुधांसोः शोकादुत्तारयन्तु मामनिशं तत्रैव विहृतिभाजो धातृमुखानां च कारणे सानां सृष्ट्यादिरूपिकास्ताः शमयं त्वखिलाः कलाश्च सन्तापं कीनासवरुणकिन्नरराजदिगन्तेषु रत्नगेहस्य कलयामि तान् यजस्रं कलयन्त्मायुष्यमर्घ्यपात्राणि पात्रस्थलस्य पुरतः पद्मारमणविधिपार्वतीसानां भवनानि शर्मणेनो भवन्तु भासा प्रदीपितजगन्ति सदनस्यानलकोणे सततं प्रणमामि कुण्डमाग्नेयं तत्र स्थितं च वह्निं तरलशिखाजटिलमम्बिकाजनकं तस्यासुरदिशितादृशरत्नपरिस्फुरितरत्ननवकाढ्यं चक्रात्मकं शताङ्गं शतयोजनमुन्नतं भजे दिव्यं तत्रैव दिशि निषण्णं तपनीयध्वजपरम्पराश्लिष्टं रथमपरं च भवान्याः रचयामो मनसि रत्नमयचूडं भवनस्य वायुभागे परिष्कृतो विविधवैजयन्तीभिः रचयतु मुदं रथेन्द्रः सचिवे सान्याः समस्तवन्द्यायाः कुर्मोधिहृदयमनिशं क्रोडास्यायाः शताङ्गमूर्धन्यं रुद्रदिशि रत्नधाम्नो रुचिरपताका प्रपञ्चकं चुकितं
परतो देवी धाम्नः प्रणीतवासाः मनुस्वरूपिण्यः कुर्वन्तु रश्मिमाला कृतयः कुशलानि देवता निखिला प्राग्द्वारस्य भवानी धाम्नः पार्श्वद्वया रचितवासे मातङ्गी किटिमुख्यौ मणिसदने मनसि भावयामि चिरं योजनयुगला भोगा तत्क्रोशपरिणाहयैव भित्त्वा च चिन्तामणिगृहभूमिः जीयादाम्नायमयचतुर्द्वारा द्वारे द्वारे धाम्नः पिण्डीभूता नवीनबिम्बाभाः विदधतु विपुलां कीर्तिं दिव्यां लौहित्यसिद्धयो देव्यः मणिसदनस्यान्तरतो महनीये रत्नवेदिका मध्ये बिन्दुमयचक्रमीडे पीठानामुपरि विरचितावासं चक्राणां सकलानां प्रथममधः सीमफलकवास्तव्याः अणिमादिसिद्धयो मामवन्तु देवी प्रभास्वरूपिण्यः अणिमादिसिद्धिफलकस्योपरि हरिणाङ्कखण्डकृतचूडाः भद्रं पक्ष्मलयन्तु ब्राह्मी प्रमुखाश्च मातरोऽस्माकं तस्योपरि मणिफलके तारुण्योत्तुङ्गपीनकुचभाराः संक्षोभिणी प्रधानाः भ्रान्तिं विद्रामयन्तु दशमुद्राः फलकत्रयस्वरूपे पृथुले त्रैलोक्यमोहने चक्रे दीव्यन्तु प्रकटाख्यास्तासां कर्त्रीं च भगवती त्रिपुरा तदुपरि विपुले धिष्ण्ये तरलदृशस्तरुणकोकनदभासः कामाकर्षिण्याद्याः कलये देवी कलादरसिखण्डाः सर्वाशा परिपूरकचक्रेऽस्मिन् गुप्तयोगिनी सेव्या त्रिपुरेशी मम दुरितं तुद्यात्कण्ठावलम्बिमणिहारा तस्योपरि मणिपीठे ताम्राम्भोरुहदलप्रभाशोणाः ध्यायाम्यनङ्गकुसुमा प्रमुखा देवीश्च विधृतकूर्पासाः संक्षोभकारकेऽस्मिंश्चक्रे श्रीत्रिपुरसुन्दरी साक्षात् गोप्त्री गुप्ततराख्या गोपायतु मां कृपार्द्रया दृष्ट्या संक्षोभिणी प्रधानाः शक्तिस्तस्योर्ध्ववलयकृतवासाः आलोलनीलवेणीरन्तः कलयामि यौवनोन्मत्ताः सौभाग्यदायकेऽस्मिंश्चक्रे श्रीत्रिपुरवासिनी जीयात् शक्तिश्च सम्प्रदायाभिधाः समस्ताः प्रमोदयं त्वनिशं मणिपीठोपरि तासां महति चतुर्मस्तविस्तृते वलये सन्ततविरचितवासाः शक्तिः कलयामि सर्वसिद्धिमुखाः सर्वार्धसाधकाख्ये चक्रे मुष्मिन् समस्तफलधात्री त्रिपुरा श्रीर्मम कुशलं दिवतादुत्तीर्णयोगिनी सेव्या तासां निलयस्योपरि धिष्ण्ये कौसुम्भकञ्चुकमनोज्ञाः सर्वज्ञाद्या देव्यः सकलाः सम्पादयन्तु मम कीर्तिं चक्रे समस्तरक्षाकरणां यस्मि
समस्तजनसेव्यां मनसि निगर्भासहितां मन्ये श्रीत्रिपुरमालिनीं देवीं सर्वज्ञा सदनोपरि चक्रे विपुले समाकलितगेहाः वन्दे वसिनीमुख्याः शक्तिः सिन्धूररेणुसोणरुचः श्रीसर्वरोगहराख्ये चक्रेऽस्मिं त्रिपुरपूर्विकां सिद्धां वन्दे रहस्यनाम्ना वेद्याभिः शक्तिभिः सदा सेव्यां वसिनी गृहोपरिष्टाद् विंशतिहस्तोन्नते महापीठे शमयन्तु शत्रुवृन्दं शस्त्राण्यस्त्राणि चादिदम्पत्योः शस्त्रसदनोपरिष्टाद् वलये बलवैरिरत्नसङ्घटिते कामेश्वरी प्रधानाः कलये देवीः समस्तजनवन्द्याः चक्रेऽत्र सर्वसिद्धिप्रदनामनि सर्ववर्गफलदात्री त्रिपुराम्बावतु सततं परापररहस्ययोगिनी सेव्या कामेश्वरी गृहोपरि वलये विविधमनुसम्प्रदायज्ञाः चत्वारो युगनाथा जयन्तु मित्रे सपूर्वका गुरवः नाथभवनोपरिष्टान् नानारत्नचयमेदुरे पीठे कामेस्याद्या नित्याः कलयन्तु मुदं तिथिस्वरूपिण्यः नित्या सदनस्योपरि निर्मलमणिनिवह विरचिते धिष्ण्ये कुशलं षडङ्गदेव्यः कलयन्त्वस्माकमुत्तरलनेत्राः सदनस्योपरि तासां सर्वानन्दमयनामके बिन्दौ पञ्चब्रह्माकारं मञ्चं प्रणमामि मणिगणाकीर्णं परितो मणिमञ्चस्य प्रलम्बमाना नियन्त्रिता पाशैः मायामयी जवनिका मम दुरितं हरतु मे च कच्छाया मञ्चस्योपरि लम्बन्मल्लिपुन्नागमल्लिकाभरितं हरिगोपमयवितानं हरतादालस्य मनिसमस्माकं पर्यङ्कस्य भजामः पादान् बिम्बाम्बुदेन्दुहेमरुचः अजहरिरुद्रे समया ननलासुरमारुते सकोणस्थान् फलकं सदा शिवमयं प्रणौमि सिन्दूररेणुकिरणाभम् आरभ्याङ्गेसीनां सदनात्कलितं च रत्नसोपानं पट्टोपधानगण्डकचतुष्टयस्फुरितपाटलास्तरणं पर्यङ्कोपरि घटितं पातु चिरं हंसतोलशयनं नः तस्योपरि निवसन्तं तारुण्यश्रीनिषेवितं सततम् आवृन्तफुल्लहल्लकमरीचिकापुञ्ज मञ्जुलच्छायं सिन्दूरसोणवसनं शीतां सुस्तबकचुम्बितकिरीटं कुङ्कुमतिलकमनोहर कुटिलालिकहसितकुमुदबन्धुशिशुं पूर्णेन्दुबिम्बवदनं पुल्लसरोजातलोचनत्रितयं तरलापाङ्गतरङ्गितशपराङ्कनशास्त्रसम्प्रदायार्थं मणिमयकुण्डलपुष्यन् मरीचिकल्लोलमांसलकपोलं विद्रुमसहोदराधर विसृमर
सुस्मितकिशोरसञ्चारम् आमोदिकुसुमशेखरमानीलभ्रूलतायुगमनोज्ञं वीटीसौरभवीची द्विगुणितवक्त्रारविन्दसौरभ्यं पाशाङ्कुशेक्षुचाप प्रसवशरस्फुरितकोमलकराब्जं काश्मीरपङ्किलाङ्गं कामेशं मनसि कुर्महे सततं तस्याङ्कभुवि निषण्णां तरुणकदम्बप्रसूनकिरणाभां शीतां सुखण्डचूडां सीमन्तन्यस्तसान्द्रसिन्दूरां कुङ्कुमललामभास्वन्निटिलां कुटिलतरचिल्लिकायुगलां नाळीकतुल्यनयनां नासां चलनटितमौक्तिकाभरणाम् अङ्कुरितमन्दहासामरुणाधरकान्ति विजितबिम्बाभां कस्तूरीमकरीयुत कपोलसङ्क्रान्तकनकताटङ्कां कर्पूरसान्द्रवीटी कबलितवदनारविन्दकमनीयां कम्बुसहोदरकण्ठ प्रलम्बमानाच्च मौक्तिककलापां कल्हारदामकोमलभुजयुगलस्फुरितरत्नकेयूरां करपद्ममूलविलसत् काञ्चनमयकटक वलयसन्दोहां पाणिचतुष्टयविलसत् पाशां कुशपुण्ड्रचापपुष्पास्त्रां कूलं कशकुचशिखरां कुङ्कुमकर्दवितरत्नकूर्पासाम् अणुदायादवलग्नाम् अम्बुदशोभासनाभिरोमलतां माणिक्यखचितकाञ्ची मरीचिकाकान्तमांसलनितम्बां करबोरुकाण्डयुगलां जङ्घाजितकामजैत्रतूणीरां प्रपदपरिभूतकूर्मां पल्लवसच्छाय पदयुगमनोज्ञां कमलभवकञ्जलोचनकिरीटरत्नां सुरञ्जितपदाब्जाम् उन्मस्तकानुकम्पामुत्तरलापाङ्गपोषितानङ्गाम् आदिमरसावलम्बाम् अनिदं प्रथमोक्तिवल्लरीकलिकाम् आब्रह्मकीटजननीम् अन्तः कलयामि सुन्दरीमनिसम् कस्तुक्षितौ पटीयान् वस्तुस्तोतुं शिवाङ्कवास्तव्यम् अस्तु चिरन्तनसुकृतैः प्रस्तुतकाम्याय तन्मम पुरस्तात् प्रभुसंमितोक्तिगम्यं परमशिवोत्सङ्गतुङ्गपर्यङ्कं तेजः किञ्चन दिव्यं पुरतो मे भवतु पुण्ड्रकोदण्डम् मधुरिमभरितशरासं मकरन्दस्पन्दिमार्गणोदारं कैरविणीविटचूडं कैवल्यायास्तु किञ्चन महो नः अक्षुद्रमिक्षुचापं परोक्षमवलग्नसीमनित्रयक्षं क्षपयतु मे क्षेमेतरमोक्षरथ प्रेमपक्ष्मलं तेजः भृङ्गरुचिसङ्गरकरापाङ्गं शृङ्गारतुङ्गमरुणाङ्गं मङ्गलमभङ्गुरं मे घटयतु गङ्गाधराङ्गसङ्गिमः प्रपदजितकूर्ममूर्मिळ करुणं भर्मरुचिनिर्मथनदेहं श्रितवर्ममर्मशम्भोः किञ्चन नर्म मम शर्म निर्मातु कालकुरलाळिकालिमकन्दळविजिताळि विधृतमणिवाली मिळतु हृदि पुलिनजघनं बहुलितगळगरळ केळि किमपि महः कुङ्कुमतिलकितफाला
कुरुविन्दच्छाय पाटलदुकूला करुणापयोधिवेला काचन चित्ते च कास्तु मे लीला पुष्पं धयरुचिवेण्यः पुलिना भोगत्रपाकरश्रोण्यः जीयासुरिक्षुपाण्यः काश्चन कामारिकेलिसाक्षिण्यः तपनीयां शुकभांसि द्राक्षामाधुर्यनास्तिकवचांसि कतिचन शुचं महांसि क्षपयन्तु कपालितोषितमनांसि असितकचमायताक्षं कुसुमशरं कूलमुद्वह कृपार्द्रम् आदिमरसाधिदैवतमन्तः कलये हराङ्कवासि महः कर्णोपान्ततरङ्गितकटाक्षनिष्यन्ति कण्ठदघ्नकृपां कामेश्वराङ्कनिलयां कामपि विद्यां पुरातनीं कलये अरविन्दकान्त्यरुन्तुद विलोचनद्वन्द्वसुन्दरमुखेन्दु छन्दः कन्दलमन्दिरमन्तःपुरमैन्दुशेखरं वन्दे बिम्बनिकुरुम्बडम्बर विडम्बकच्छायमम्बरवलग्नं कम्बुगळमम्बुदकचं बिम्बोकं कमपि चुम्बतु मनो मे कमपि रमणीयरूपं कलयाम्यन्तः कदम्बकुसुमाढ्यं चम्पकसुरिचिरवेशैः सम्पादितकान्त्यलङ्कृतदिगन्तम् शम्पारुचिभरगर्हा सम्पादककान्ति कवचितदिगन्तं सिद्धान्तं निगमानां शुद्धान्तं कमपि शूलिनः कलये उद्यद्दिनकरशोणानुत्पलबन्धुस्तनन्धया पीडान् करकलितपुण्ड्रचापान् कलये कानपि कपर्दिनः प्राणान् रसनालसज्जघनया रसना जीवातु चापभासुरया घ्राणायुष्करसरया घ्रातं चित्तं कयापि वासनया सरसिजसहयुध्वदृशा शम्पालतिकासनाभिविग्रहया भासा कयापि चेतो नासामणिशोभिवदनया भरितं नवयावकाभसि च यान्वितया गजयानया दयापरया धृतयामिनीशकलया धिया कयापि क्षतामया हि वयम् अलमलमकुसुमबाणैः अबिम्बशोणैरपुण्ड्रकोदण्डैः अकुमुदबान्धवचूडैरन्यैरिह जगति दैवतं मन्यैः कुवलयसदृक्षनयनैः कुलगिरिकूटस्थबन्धुकुचभारैः करुणास्पन्दिकटाक्षैः कवचितचित्तोऽस्मि कतिपयैः कुतुकैः नतजनसुलभाय नमो नाळीकसनाभिलोचनाय नमः नन्दितगिरीसाय नमो महसे नवनीपपाटलाय नमः कादम्बकुसुमधाम्ने कायच्छाया कणायितार्यम्णे सीम्ने चिरन्तनगिरां भूम्ने कस्मैचिदादधे प्रणतिं कुटिलकबरीभरेभ्यः कुङ्कुमसब्रह्मचारिकिरणेभ्यः कूलङ्कषस्तनेभ्यः कूर्मः प्रणतिं कुलाद्रिकुतुकेभ्यः कोकनदशोणचरणात्
कोमलकुरलाळिविजितशैवालात् उत्पलसुगन्धिनयनात् उररीकुर्मो न देवतामन्याम् आपाटलाधराणाम् आनीलस्निग्धबर्बरकचानाम् आम्नाय जीवनानाम् आकूतानां हरस्य दासोऽस्मि पुंखितविलासहासस्फुरितासु पुराहिताङ्कनिलयासु मग्नं मनोमदीयं कास्वपि कामारि जीवनाडीषु ललिता पातु शिरो मे ललाटमम्बा च मधुमतीरूपा भ्रूयुग्मं च भवानी पुष्पसरा पातु लोचनद्वन्द्वं पायान्नासान् बाला सुभगादं तांश्च सुन्दरी जिह्वाम् अधरोष्ठमादिशक्तिः चक्रेसी पातु मे चिरं चिबुकं कामेश्वरी च कर्णौ कामाक्षी पातु गण्डयोर्युगलं शृङ्गारनायिकाव्यात् वदनं सिंहासनेश्वरी च गलं स्कन्दप्रसूश्च पातु स्कन्धौ बाहू च पाटलाङ्गी मे पाणी च पद्मनिलया पायादनिशं नखावळीर्विजया कोदण्डिनी च वक्षः कुक्षिं चाव्यात्कुलाचलतनूजा कल्याणी च वलग्नं कटिं च पायात् कलाधरशिखण्डा ऊरुद्वयं च पायात् उमामृडानी च जानुनी रक्षेत् जङ्घे च षोडशी मे पायात् पादौ च पाससृणिहस्ता प्रातः पातु परामां मध्याह्ने पातु मणिगृहाधीशा सर्वाण्यवतु च सायं पायाद्रात्रौ च भैरवी साक्षात् भार्यां रक्षतु गौरी पायात् पुत्रांश्च बिन्दुगृहपीठा श्रीविद्या च यशो मे शीलं चाव्याच्चिरं महाराज्ञी पवनमयि पावकमयि क्षोणिमयि गगनमयि कृपीटमयि रविमयि शशिमयि दिङ्मयि समयमयि प्राणमयि शिवे पाहि शिवे पाहि शिवे पाहि कालिकपालिनि शूलिनि भैरवि मातङ्गि पञ्चमि त्रिपुरे वाग्देवि विन्ध्यवासिनि बाले भुवनेसि पालय चिरं माम् अभिनवसिन्धूराभाम् अम्ब त्वां चिन्तयन्ति ये हृदये उपरि निपतन्ति तेषाम् उत्पलनयना कटाक्षकल्लोलाः वर्गाष्टकमिलिताभिर्वसिनी मुख्याभिरावृतां शबरीं चिन्तयतां सितवर्णां वाचो निर्यान्त्ययत्नतो वदनात् कनकशलाका गौरीं कर्णव्यालोलकुण्डलद्वितयां प्रहसितमुखीं च भवतीं ध्यायन्तो एत एव भूधनदाः शीशाम्भोरुहमध्ये शीतलपीयूषवर्षिणीं भवतीम् अनुदिनमनुचिन्तयताम् आयुष्यं भवति पुष्कलमवन्यां मधुरस्मितां मदारुणनयनां मातङ्गकुम्भवक्षोजां चन्द्रावतंसिनीं त्वां सविधे पश्यन्ति सुकृतिनः केचित् ललितायास्तवरत्नं ललितपदाभिः प्रणीतमार्याभिः प्रतिदिनमवनौ पठतां फलानि वक्तुं प्रगल्भते सैव మాఘమాసం పాడ్యమి మొదలుకొని నవమి వరకు గల శ్యామలా నవరాత్రుల
సమయంలో ఈ యొక్క ఆర్యాద్విశతిని పారాయణం చేయడము విశేషంగా చెప్పబడుతోంది. హరి ఓం.